भाम शंकराचार्य मध्यमाम रमारंजन पर्यंतां वंदे गुरु परंपरा। अस्य चर्चा सत्रस्य द्वितीय टेक्निकल सेशन मध्ये जे खलु राजन्ते ते सन्ति न केवलं भारतवर्षे अपितु अखिल ब्रह्मांडे व्याकरण शास्त्रस्य अन्यतम धुरीणाः पंडिताः आचार्याः भारतभूषण त्रिपाठी महोदयाः पुनः जे अधुना भारतभूषण त्रिपाठी महोदय अधुना लखनऊ लक्ष्मणपुर कैंपस मध्ये केंद्रीय संस्कृत विश्वविद्यालयस्य कार्यरताः सन्ति। अस्माकम् अग्रजाः ज्येष्ठाः श्रेष्ठाः वरिष्ठाः एते अधुना शब्दशास्त्रस्य जीवंत परंपरा ज्ञानं विज्ञानं च इति विषयम् अधिकृत्य स्वकीय अभिमतं स्थापयिष्यन्ति। अनन्तरम् अस्मिन् चर्चा सत्रे जे अन्यतम प्रख्याताः पंडिताः सन्ति ते सन्ति प्रोफेसर भास्करनाथ भट्टाचार्य महोदयाः। ते अधुना रवींद्र भारती विश्वविद्यालयस्य स्कूल ऑफ वैदिक स्टडीज मध्ये निर्देशकरूपेण कार्यरताः सन्ति। ते अपि वेदानां जीवंत परंपरा ज्ञानं विज्ञानं च इति विषयम् अधिकृत्य स्वकीय अभिमतं स्थापयिष्यन्ति। अत्र प्रथमतः महाविद्यालय पक्षतः अस्माकम् आचार्याणां सुमेश कुमार मिश्र महोदयानां पक्षतः निवेदयामि आचार्य भारतभूषण त्रिपाठी महोदयान् प्रति कि आचार्याः स्वकीय विचारान् समुपस्थापयन्तु। आचार्याः त्रिपाठी महोदयाः। वंदे बोधमयं नित्यं गुरुं शंकर रूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। महतः प्रमोदस्य अयम् अवसरः यद् अस्माभिः शास्त्रचर्चा अनुष्ठीयते तत्र अहं परम श्रद्धेयान् कुलपतिचरान् प्रोफेसर राधावल्लभ त्रिपाठी वर्यान् प्रणमामि। तेषाम् ऑनलाइन माध्यमेन दर्शनम् इदानीम् अभूत्। अस्य समग्र कार्यक्रमस्य आयोजकाः अथ च सीताराम वैदिक आदर्श संस्कृत महाविद्यालयस्य परम दार्शनिकाः श्रद्धेयाः प्राचार्याः डॉक्टर सोमेश कुमार मिश्रवर्याः, अस्य कार्यक्रमस्य संयोजकाः डॉक्टर शशिभूषण मिश्र महोदयाः एवं अस्माकं आत्मीयाः डॉक्टर राजेश्वर द्विवेदी महोदयाः, डॉक्टर सुधाकर मिश्र वर्याः वर्तन्ते न वा? सन्ति। अत्र लघुचित्रं दृश्यते। एवं समक्षं राराज्यमानाः अस्माकं समेपि आदरणीयाः आचार्याः विदुष्यश्च। भवतां समेषाम् अभिनन्दनं, भवतः सर्वान् प्रणमामि। अस्य सत्रस्य विषयः वर्तते शब्दशास्त्रस्य जीवंत परंपरा ज्ञानं विज्ञानं च। वस्तुतः शब्दशास्त्र इति पदेन अस्माभिः शब्दानुशासनम् इति गृह्यते। भगवता भाष्यकारेण अस्पशान्निके लिखितं यत् अथ शब्दानुशासनम्। तत्र अथ शब्दानुशासनम् इत्यत्र शब्दानुशासनं नाम
शब्दशास्त्रम्। तत्र शब्दशास्त्रस्य सर्वत्र गतिः वर्तते। शब्दं विना न कश्चन प्रकाशः प्रकाशते। यतोहि शब्दः प्रकाशस्यापि प्रत्यवमर्शिनी प्रकाशिका वर्तते। प्रकाशः स्वयमेव न प्रकाशते। प्रकाशस्य कृतेपि कश्चन आधारः स्यात्। यथा सूर्यः प्रकाशस्वरूपः वर्तते, किंच तत्र सूर्यमण्डलस्य आवश्यकता वर्तते। अग्निः तस्य स्वतः ज्ञानं न भवति यदि काष्ठादि कश्चन आश्रयः न भवेत्। तथैव ज्ञानस्यापि प्रकाशः तदैव भवति यदा तस्य कश्चन आधारः स्यात्। तर्हि ज्ञानस्य अभिव्यक्तेः आधारः वर्तते शब्दः। अतएव उक्तं यत् शब्दस्य या वाग्रूपता वर्तते, इयं वाग्रूपता चेत् उत्क्रामेत तदा प्रकाशः न प्रकाशेत। यतोहि अयं शब्दः प्रकाशस्य प्रत्यवमर्शनी शक्तिः वर्तते। तथैव शब्दस्य शक्तिः कालशक्तिः वर्तते। यया कालशक्त्या शब्दः सर्वान् पदार्थान् विभजते, शक्तिमतोरभेदः। शब्दः शब्दस्य या शक्तिः, वस्तुतः उभयोः तादात्म्यं वर्तते। तथापि तत्र भेदः आरोप्यते। तस्य भेदादेव पदार्थेषु भेदः जायते। व्याकरणशास्त्रस्य उपास्य विषयः वर्तते शब्दब्रह्म। यथा सर्वेषां शास्त्राणां किमपि उपजीव्यभूतं भवति, यथा वेदान्तशास्त्रस्य सच्चिदानन्दब्रह्म, साहित्यशास्त्रे रसो वैसः, न्यायशास्त्रे प्रमाण प्रमेय संशय प्रयोजन इत्यादि तत्वज्ञानात् निश्रेयसाधिगमः। तथैव शब्दशास्त्रस्यापि किमपि लक्ष्यं वर्तते। तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिभूतं प्रकाशते। इयं सा मोक्षमाणानाम् असीमा राजपद्धतिः। तर्हि मोक्षः इति परमप्रयोजनं वर्तते व्याकरणशास्त्रस्य। अतएव चत्वारि शृङ्गा त्रयस्य पादा द्वे शीर्षे सप्तहस्तासो यस्य त्रिधा बद्धो वृषभोरोर्वीति महोदेवो मर्त्याम् आविवेश। यः महता देवः वर्तते, महता देवेन नः साम्यं स्यात्। अपवर्गः मोक्षः कदा व्याकरणदृष्ट्या अपवर्गः कदा प्राप्यते, तदा भगवता पतञ्जलिना लिख्यते यत् यः महान् देवः वृषभः सः अभीष्टफलं प्रददाति। तस्मात् तस्य वृषभः इति संज्ञा वर्तते। शब्दस्य एका संज्ञा वृषभः इति संज्ञा। वर्षणात् सः वृषभः अभीष्टफलवर्षणं करोति, अतः शब्दः वृषभः वर्तते। तेन वृषभेन शब्दब्रह्मणः सह तादात्म्यम् ऐक्यं भवेत्। तदर्थम् अस्माभिः शब्दशास्त्रम् उपासनीयम्। तत्र शब्दशास्त्रस्य वस्तुतः महती परंपरा वर्तते। कश्चन वदति यत् शब्दशास्त्रस्य परंपरा, अस्याः परंपरायाः आचार्यः
भगवान् शिवः वर्तते। यतोहि भगवता शिवेन भगवान् पाणिनिः विद्याम् अधिगतवान्। भगवतः शिवात् एव येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। तत्र शब्दस्य या अभिव्यक्तिः भवति तत्र निमित्तभूतेन वर्णाः भवन्ति। तत्र द्विषष्ठिः त्रिषष्ठिः चतुष्षष्ठी वा वर्णाः शम्भुमते स्मृताः। तत्र अयुण यद् अस्माभिः पठ्यते यद् व्याकरण पाणिनीय व्याकरणशास्त्रस्य आधारभूत तत्त्वं वर्तते अ इ उ ऋ एवं। तत्र उच्यते यत् अ इ उ इत्यादि ये शब्दाः अनुबन्धरहिताः ते अनादिभूताः वेदनिरूपिताः। तत्र ये अनुबन्धाः वर्तन्ते ते अनुबन्धाः भगवता महेश्वरेण संयुक्ताः। आचार्येण तत्र भगवान् नागेशः लक्षब्देन्दुशेखरे लिखति यत् अनुबन्धाः आचार्येण कृताः। तत्र आचार्यपदेन भगवतः महेश्वरस्य अवबोधो भवति। तत्र शब्दः सर्वत्र अनुविद्धं वर्तते। न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। सर्वं ज्ञानं शब्दानुविद्धं वर्तते। प्राणिनां यो हि व्यवहारः भवति पशि प्रभृतयः ये सन्ति तेषामपि व्यवहारः शब्देनैव भवति। अथ च ये विवेकशीलाः शास्त्राध्ययनतत्पराः मानवाः तेषामपि व्यवहारः शब्देनैव भवति। परञ्च अस्माकं यो हि शब्दः वर्तते पशुपक्षिणां यो हि शब्दः वर्तते तत्र अस्ति कश्चन भेदः। तेषां शब्दे भेदः न दृश्यते, स्वरभेदः दृश्यते, किंच तस्मिन् शब्दे अस्माभिः पार्थक्यं कर्तुं न शक्यते। कियन्ताः वर्णाः सन्ति, कति पदानि सन्ति, कति वाक्यानि सन्ति, सुबन्तवाक्यं तिङन्तवाक्यं वा इति अस्माभिः वक्तुं न शक्यते। ध्वनिः श्रूयते, गङ्गायामपि ध्वनिः भवति वीचि मध्ये, परञ्च सः अव्यक्तध्वनिः वर्तते। अतः भगवता भाष्यकारेण आदौ एव पश्पसान्निके स्वयमेव तेन शंका उद्भाविता यत् शब्दः कः। तदा उच्यते येनोच्चारितेन सास्नालाङ्गुलककुदुखुर्विषाणिनां सम्प्रत्ययो भवति स शब्दः। तत्र येन ध्वनिना, अत्र यत् पदार्थः ध्वनिः पदार्थः, येन ध्वनिना उच्चारितेन, उच्चारितेन अर्थात् प्रकाशितेन अभिव्यक्त ध्वनिभिः प्रकाशितेन संप्रत्ययो भवति। कस्य संप्रत्ययो भवति? सास्नालाङ्गुलककुदुखुर्विषाणिनां संप्रत्ययो भवति। तर्हि प्रकाशितेन स्फोटेन सास्नादि पदार्थानां ज्ञानं भवति। अतः अयमेव शब्दः अस्माभिः यः श्रूयते तेन अर्थबोधो न जायते।
तत्र श्रवणे तदनंतर कश्चन व्यापारो भवति, तदनंतर शब्दस्य अभिव्यक्तिः भवति। अर्थात ध्वनिः पृथक् वर्तते, शब्दः कश्चन पृथक् वर्तते। ध्वनि भिन्नः शब्दः। व्यवहारे अस्माभिः दृश्यते, चिन्त्यते यत् यह ध्वनिः वर्तते स एव शब्दः, परञ्च वस्तुतः तथा नास्ति। ध्वनिः पृथक् वर्तते, शब्दः पृथक् वर्तते। यतोहि यदि ध्वनिः एव शब्दः स्यात् तदा यदा भवान् हृदि कश्चन विचारयति तदा विचारस्य माध्यमः शब्द एव भवति। तत्र बुद्धौ सर्वं चिन्तनं भवति, तत्र ध्वनिः न भवति। सर्वे शब्दाः आयान्ति, मन्त्राः उद्भाविताः भवन्ति, अस्माभिः जप इति क्रियते, तस्य माध्यमः शब्द एव वर्तते, तत्र तु ध्वनिः नास्ति। अतः ध्वनिः कश्चन पृथक् पदार्थः, शब्दः कश्चन पृथक् पदार्थः वर्तते। स च शब्दः कः इति जिज्ञासायामेव भगवता पाणिनिना, भगवता भाष्यकारेण उक्तं शब्दः कः। तथा तैः उक्तं यत् येनोच्चारितेन ध्वनिः, यः बोधकः शब्दः वर्तते तस्य बोधकस्य शब्दस्य ध्वनिः व्यञ्जकः वर्तते। अर्थात् शब्दः ध्वनिव्यङ्ग्यः वर्तते। ध्वनिः व्यञ्जकः, शब्दः व्यङ्ग्यः। अयं च शब्दः कः तदा भाष्यकारेण उक्तं यत् येनोच्चार्यते। अस्यैव परिभाषा श्रीमता भर्तृहरिणापि वाक्यपदीय ग्रन्थे अकारि। तत्र द्वा उपादान शब्देषु शब्दौ शब्दविदो विदुः, एको निमित्तं शब्दानाम् अपरो अर्थः प्रयुज्यते। तत्र उपादान शब्देषु द्वौ शब्दौ शब्दविदः शब्दतत्त्वज्ञाः विदुः जानन्ति। उपादान अर्थात वाचक शब्द। वाचक शब्देषु ये शब्दाः शास्त्रेषु प्रयुज्यन्ते ते शब्दाः, तेषु शब्देषु द्वौ शब्दौ शब्दतत्त्वज्ञाः जानन्ति। तौ कौ शब्दौ तदा तैः उच्यते ध्वन्यात्मकः शब्दः, स्फोटात्मक शब्दश्च। तत्र एकः निमित्तं शब्दानाम् अपरो अर्थः प्रयुज्यते। एकः शब्दानां निमित्तं वर्तते। यः ध्वन्यात्मकः शब्दः वर्तते सः ध्वन्यात्मकः शब्दः, यः वक्ता वर्तते, वक्त्रा वक्तुः जायमानः यः ध्वनिः, सः ध्वनि यः श्रोता वर्तते तस्य कर्णेन्द्रियेण हृदि देशे गच्छति। तत्र गत्वा यः अक्रमरूपेण स्थितः शब्दः वर्तते, आण्डभावम् इव आपन्नः शब्दः वर्तते। अर्थात् हृदि शब्दः वर्तते, स च शब्दः निष्क्रमः वर्तते, निष्क्रियः वर्तते, पूर्वापररहित शब्दः वर्तते। तत्र कश्चन भेदो नास्ति। स शब्दः ध्वनिना अभिव्यज्यते। तत्र यथा ध्वनिः, यथा क्रमं ध्वनिः तत्र गच्छति, तेन क्रमेण स्फोटः अभिव्यक्तो भवति। अयमस्ति अभिव्यक्तवादः। तत्र एकः सन्देहो भवति। यथा नैयायिकाः सन्ति, ते वदन्ति ध्वनिः शब्दः। तत्र यदि ध्वनिः शब्दः तदा को दोषः? तदा उच्यते यदि ध्वनिः शब्दः तर्हि
राम इति शब्द समुदायः कथं स्यात्? यतोहि तसर्थापत्ति रूपार्थस्य वाचकः राम इति समुदायः वर्तते। तत्र शब्दः राम शब्दः समुदायात्मकः शब्दः। यदि ध्वनिः शब्दः वर्तते तदा समुदायात्मकः शब्दः अस्माभिः नोपलभ्यते। कथम्? एकः ध्वनिः उत्पद्यते, तदनन्तरं द्वितीयक्षणे तस्य नाशो जायते, तस्मिन् क्षणे पुनः अपरः ध्वनिः उत्पद्यते। रकारोच्चारिते सति यदा तस्य विनाशो जायते तदा अकारस्य उच्चारणं भवति, तस्मिन् विनष्टे सति मकारस्य उच्चारणं भवति। तर्हि यथाक्रमं ध्वनेः उत्पत्ति विनाशो भवति, तदा राम इति समुदायस्य एककालावच्छेदेन उपस्थितिरेव न भवति। तर्हि तसर्थापत्तिरूपार्थस्य वाचकः कः वर्तते? रा इति शब्दः प्राप्यते। यदि रा इति शब्दः वर्तते चेदुच्यते तर्हि तस्य अर्थस्य वाचकः रा एव स्यात्। तर्हि अन्येषां वर्णानां का आवश्यकता विद्यते? यदि उच्यते मकारोत्तरवर्ती अन्तिमः यः अकारः वर्तते स अकारः एव तस्य अर्थस्य वाचकः, तर्हि पूर्व ध्वनीनां का आवश्यकता वर्तते? तर्हि शब्दः समुदायात्मकः शब्दः अस्माभिः कथं प्राप्यते? ध्वनिः शब्दः इति तदा नैयायिकैः स्वदृष्ट्या समाधीयते यत् वस्तुतः ध्वनिः विनश्यते, किंच ध्वनेः संस्कारः जायते। बुद्धौ तस्य संस्कारः यथाक्रमं जायते। यथा अस्माभिः रा उक्तं तदनन्तरम् आ उच्चारितं, मकारोच्चारितं, मकारोत्तरवर्ती अकारः मया उच्चारितः। सर्वेषां तत्र बुद्धौ संस्कारः जातः। तेन अन्तिमो यः संस्कारः वर्तते तेन अंतिम संस्कारेण राम इति रूपार्थस्य बोधो जायते। तदा उच्यते यदि संस्कारेण अर्थबोधो भवति तदा अस्माभिः उच्यते नदी। तत्र आदौ नकारस्य संस्कारः, पश्चात् अकारस्य, दकारस्य, दीर्घ ईकारस्य, तेषां संस्कारः जातः। परञ्च संस्कारे व्यत्यासोऽपि भवति। यथा अहं वदामि अत्र 40 छात्राः सन्ति, तेषां नाम चेत् मया गृह्यते, तदनन्तरम् अहं भवन्तं वदिष्यामि यत् भवान् यथा अहम् उक्तवान् भवान् अपि वदतु। तर्हि किं भवान् तेन क्रमेण भवान् वदिष्यति? नहीं, तत्र कश्चन व्यत्यासो भविष्यति। बुद्धौ पदार्थाः समागताः, परञ्च यः मया प्राथम्येन उच्चारितः द्वितीयत्वेन उच्चारितः शब्दः स्यात्, तत्र भवतां बुद्धौ संस्कारस्य व्यत्यासात् तत्र व्यतिक्रमो भविष्यति। तथैव नदी यदा अस्माभिः उच्चारितः भवतां बुद्धौ न द इ इत्यस्य संस्कारः सञ्जातः, परञ्च तस्य संस्कारस्य व्यत्यासोऽपि भवितुं शक्यते। तदा नदी इत्यनेन दीन इत्यस्यापि बोधः स्यात्। रसः इति कथनेन संस्कार व्यत्यासात् सरः इत्यस्य बोधः स्यात्। अतः ध्वन्यात्मक शब्दः यदि स्यात् तदा तेन जायमानः यः संस्कारः तस्य संस्कारस्य व्यत्यासेन तत्र अर्थबोधेपि व्यत्यासो भविष्यति। अतः ध्वन्यात्मक शब्दात् कश्चन विलक्षणः शब्दः वर्तते। अतः भाष्यकारेण उक्तं यत् स शब्दः स्फोटात्मकः शब्दः। स्फोटः शब्दः ध्वनिः शब्दगुणः। तर्हि अयं स्फोटः मध्यमावाचि स्थितः स्फोटः वर्तते। चतस्रः वाचः सन्ति, परा, पश्यन्ति, मध्यमा, वैखरी। तत्र
परावाक् मूलचक्रस्था पश्यन्ती नाभिसंस्थिता मध्यमा हृदि संस्था संस्थिता मध्यमा वाक् हृदि संस्थिता वैखरी वाक् कंठदेशगा। तर्हि या मध्यमा वाक् वर्तते सा मध्यमा वाक् एव स्फोट पदेन अभिधीयते। अयमेव स्फोटः शब्दः। तत्र स्फोट शब्दस्य या अवधारणा वर्तते सा अवधारणा कथम् अस्माभिः कृता। तत्र उच्यते यत् स्फोटस्य का आवश्यकता, अयं शब्दः स्फोटात्मकः शब्दः इति कथम् अस्माभिः वैयाकरणैः उच्यते। तत्र अस्य का तादृशी विशेषता वर्तते। तदा उच्यते यत् शब्दः समूहात्मकः शब्दः स्यात्। रामः गृहं गच्छति इति समूहरूपः शब्दः स्यात्। तस्य समूहात्मक शब्दस्य उपलब्धये अस्माभिः स्फोटभूतः शब्दः स्वीक्रियते। तत्र भवद्भिः उच्यते यत् तत्र यः शब्दः वर्तते मध्यमावाची स्फोटात्मकः शब्दः, स शब्दः आण्डभावम् इव आपन्नः वर्तते। तत्र कश्चन क्रमः न विद्यते, तत्र कश्चन पूर्वापरो न विद्यते। तर्हि पूर्वापरो यदि नास्ति तदा यथाक्रमं बोधः कथं जायते। तत्र कश्चन आकारः न विद्यते, कश्चन क्रमः न विद्यते स्फोटात्मके शब्दे। तर्हि बोधस्तु यथाक्रमं भवति। कश्चन बोधे रामः गृहं गच्छति, अत्र तु कश्चन आकारः विद्यते। स्फोटे भवता उच्यते तत्र न कश्चन आकारः वर्तते। तदा उच्यते वस्तुतः शब्दः निष्क्रियः निरवयवः निश्चेष्टः वर्तते, किंच ध्वनिः सक्रमः वर्तते। ध्वनिः सक्रियः वर्तते, पूर्वापरिभावभूतः ध्वनिः वर्तते। तेन ध्वनिना स्फोटः अभिव्यक्तो भवति। अतः तस्मात् तत्र क्रमः जायते। परञ्च यथा अस्माभिः उक्तं यत् न्यायशास्त्रे ध्वनिः शब्दः वर्तते, तर्हि तत्र ध्वनिना संस्कारः जायते, तेन संस्कारेण अर्थबोधो भवति। तत्र दोषः कुत्र समागतः, यत् संस्कारस्य व्यत्यासो भवति। तत्र व्यत्यासात् नदी इत्यनेन दीनि इत्यस्य बोधो न स्यात्, रसः इति कथनेन सरः इत्यस्य बोधो न स्यात्। कथं संस्कार व्यत्ययात् एतादृशः बोधः भवितुं शक्यते। तदर्थम् अस्माभिः स्फोटस्य कल्पना क्रियते। तदा तत्रापि अस्माभिः उच्यते यत् यदा नदी इति ध्वनिः सञ्जातः, तेन ध्वनिना यथाक्रमं तत्र न अ द इ इत्यस्य बुद्धौ संस्कारः जातः, स्फोटः तेन क्रमेण अभिव्यक्तो अभूत्। तर्हि स्फोटेपि तादृशः कश्चन संस्कारः, संस्कारे व्यत्यासः भवेत्। जी भैया अभी अभी करते भैया प्रणाम। तत्र उच्यते यत् अत्र कः भेदः। यदा अस्माभिः राम इति ध्वनिः क्रियते, तेन ध्वनिना किं भवति, राम शब्दस्य रकार ध्वनिना राम इति शब्द राम इति समूहस्य अतीव स्फुट रूपेण तत्र बोधो भवति, क्रमः भवति। तर्हि यः अन्तिमः ध्वनिः भवति तदा सः स्फुटतमः भवति। स्फुटः स्फुटतरः स्फुटतमः। तत्र विकासः यथा प्रकाशः, प्रकाशस्य गतिः चेत् मंदा वर्तते, तदा वस्तु सम्यक्तया न दृश्यते।
परञ्च सर्वे पदार्थाः सन्ति इति बुद्धौ प्रतिभाति। तथैव यथा राम इति अस्माभिः रा इति ध्वनिः कृतः, तेन रा इति ध्वनिना सम्पूर्ण शब्दः अभिव्यक्तो अभवत्। तदनन्तरं या अकारध्वनिः जातः, मकारध्वनिः जातः, मकारोत्तरवर्ती अकारध्वनिः जातः, यः अन्तिमो ध्वनिः जातः, तेन अन्तिमध्वनिना सह स्फोटः अभिव्यक्ततमः भवति। अतः तत्र कश्चन व्यत्यासो न भवति, सहैव अवबोधो भवति पदार्थस्य। अतएव स्फोटात्मकः शब्दः अस्माभिः स्वीक्रियते। अयं स्फोटः वस्तुतः ध्वनिः तस्य स्फोटस्य व्यञ्जकः वर्तते। अतः ध्वनिस्फोट मध्ये व्यङ्ग्यव्यञ्जकभावसम्बन्धो वर्तते। ध्वनेः अपि भेदः वर्तते। एकः प्राकृतध्वनिः, अपरश्च वैकृतध्वनिः। प्राकृतध्वनिना स्फोटः अभिव्यक्तो भवति। प्राकृतध्वनिः या प्रथमध्वनिः वर्तते, सः ध्वनिः प्राकृतध्वनिः वर्तते। ध्वनेः अनन्तरं, प्राकृतध्वनेः अनन्तरं यो हि घोषः जायते, स घोषः वैकृतध्वनिः इति। तत्र प्राकृतध्वनौ भवति भेदः ह्रस्व दीर्घ प्लुतादयः। तत्र प्राकृतध्वनेः यः कालः, सः कालः शब्दस्य इति उपचर्यते। स्फोटभेदे प्राकृतध्वनेः कालः उपचर्यते। तर्हि स्फोटस्य अभिव्यक्तौ प्राकृतध्वनेः कारणता विद्यते। एवंच यः वैकृतध्वनिः वर्तते, प्राकृतध्वनेः अनन्तरं जायमानः वैकृतध्वनिः वर्तते, तेन ध्वनिना स्फोटे कश्चन भेदो न दृश्यते। तत्र वैकृतध्वनेः कः भेदः? द्रुत मध्यम विलम्बित इति भेदाः वैकृतध्वनेः वर्तन्ते। एवंच प्राकृतध्वनेः भेदः ह्रस्व दीर्घ प्लुतादयः भेदाः। एवमेव यो हि शब्दः वर्तते, तस्मिन् विषये अस्माभिः उक्तं यत् स्फोटः शब्दः। तत्र भर्तृहरिकारेण स्फोटः शब्दः कः इति विषये त्रयः पक्षाः तैः निरूपिताः। तेन उक्तं यत् वायुः शब्दः एकः पक्षः, अपरः पक्षः अणुः शब्दः, तृतीयः पक्षः ज्ञानं शब्दः। तत्र वायुः शब्दः वस्तुतः व्यवहारेपि अस्माभिः दृश्यते यत् वायौ शब्दः जायते। तत्र यदा जठराग्नि प्रदेशे गतः वायुः, तेन संस्कारेण संस्कारितः वायुः ऊर्ध्वदेशं गच्छति। तर्हि मूर्ध्नि अभिहितः वायुः पुनः प्रत्यावर्तयति। तदा कंठताल्वादिषु तस्य अभिघातो जायते वायोः। तेन अभिघातेन वायुः एव शब्दरूपत्वं प्राप्नोति। अतः वायुः शब्दः इति पक्षः। एवमेव एकः पक्षः वर्तते यत् अणुः शब्दः। तत्र अणुः कथनेन कस्य बोधो भवति? तत्र सांख्यदर्शने उच्यते यत् रसतन्मात्रा, रूपतन्मात्रा, गन्धतन्मात्रा, स्पर्शतन्मात्रा। तत्र रूपतन्मात्रा गन्धतन्मात्रा इत्यनेन पृथिव्याः उत्पत्तिर्जायते।
तथैव रसतन्मात्रा वर्तते, तेन जलस्य उत्पत्तिर्जायते। तथैव शब्दतन्मात्रा वर्तते, तेन शब्दस्य स्थूलरूपता या अस्माभिः दृश्यते, सा स्थूलरूपता शब्दतन्मात्रेण अस्माभिः अवबुध्यते। अतः शब्दस्य अणुरूपः शब्दतन्मात्रा वर्तते, तेन शब्दतन्मात्रेण शब्दस्य स्थूलरूपत्वं जायते। तथैव तत्र एका कारिका भगवता भर्तृहरिणा लिखितं यत् वायोः अणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते, अणवः सर्वशक्तित्वात् छाया तप तमः शब्दभावेन परिणामिनः। तत्र छाया तप तमः शब्दभावेन परिणामिनः। अणोः छाया तप तमः शब्दभावेन इत्यस्य तात्पर्यं किं वर्तते? तैः युगपत् समेषां तत्र उल्लेखः भगवता भर्तृहरिणा कृतं, किञ्च तत्र अस्ति भेदः। छाया तप तमः इत्यस्य ज्ञानं रूपतन्मात्रेण जायते, रूपतन्मात्रया जायते। अशब्दभावस्य उत्पत्तिः शब्दतन्मात्रेण जायते, तन्मात्रया जायते। अतः तत्र वाक्यद्वयं नियोजनीयं, छाया तप तमः शब्दभावेन परिणामिनः इत्यत्र रूप तन्मात्रेण छाया तप तम इत्यादीनाम् आविर्भावः जायते, शब्द तन्मात्रेण शब्दाख्य पद वाक्यादीनाम् अभिव्यक्तिः जायते। तत्र शब्दस्य या सूक्ष्मा अवस्था सा शब्दतन्मात्र रूपा, तस्य या स्थूलतमा रूपा सा वाक्य रूपेण पद रूपेण जायते। वस्तुतः एकः पक्षः वर्तते, शब्दः ज्ञानं वर्तते। तत्र ज्ञानं शब्दः वर्तते, अर्थात् यथा वेदान्तदर्शने अस्माभिः उच्यते यत् कस्यचित् पदार्थस्य ज्ञानं कथं जायते। अस्माकम् अन्तःकरणवृत्तिः बहिः गच्छति, अथ च यः विषयः वर्तते, बाह्यपदार्थः वर्तते, अस्माकम् अन्तःकरणवृत्तिः तदाकाराकारिता भवति। तेन पदार्थस्य तदनन्तरं पदार्थस्य बोधो जायते, अर्थात अंतःकरणस्य तादृशः विपरिणामो जायते। यदि घटः इत्यस्य बोधः भवति तदा अंतःकरणं घटाकाराकारितो भवति। तथैव ज्ञानम् अपि बाह्यपदार्थ विषयकं यज्ज्ञानं हृदि वर्तते, तस्य ज्ञानस्य यदा अभिव्यक्तिः जायते तदा तदेव ज्ञानं शब्दरूपतां प्राप्नोति। यो हि विषयः वर्तते अद्य अस्य शब्दशास्त्रस्य परंपरा यदा अस्माभिः उक्तं यत् शब्दः ज्ञानं वर्तते, ज्ञानं च कुत्र भवति? कंक्लूजन में चलिए। अच्छा अच्छा अच्छा, दूसरा इतोपि अन्यः आगतवान् अस्ति। ओहो हो हो। तर्हि शब्दः ज्ञानं वर्तते, ज्ञानं च आत्मनि तादात्म्येन वर्तते। तत्र एका परंपरा इति विषयः तत्र आसीत्। तत्र भगवता अस्माकं ये गुरुवः परम श्रद्धेयाः रामप्रसाद त्रिपाठी गुरुवर्याः, तैः उक्तं यत्
ज्ञानं शब्दः वर्तते तस्मिन् पक्षे किं भवति यदा अस्माभिः पठ्यते नीतोपस्थितिकः प्रातिपदिकार्थः इत्यत्र नीपूर्वकं धातोः व्यापकत्वम् अर्थः व्यापकता च यत्किञ्चित् निष्ठव्याप्यता निरूपिता भवति तत्र अस्माभिः उच्यते व्याप्य व्यापकयोः समानाधिकरण्यं तत्र शब्दः समवाय संबंधेन आकाशे वर्तते ज्ञानं च समवाय संबंधेन आत्मनि वर्तते कथम उभयोः समानाधिकरण्यं तत्र अस्माभिः स्वविषयक श्रावण प्रत्यक्ष समवायित्व संबंधेन शब्दस्य आत्मनि स्थितिः क्रियते एवं ज्ञानं तत्र समवायेन वर्तते परञ्च श्रीमता गुरुचरणेन उक्तं यत् यदा ज्ञानं शब्दः वर्तते अथायम् आन्तरो ज्ञाता सूक्ष्मवागात्मनि स्थितः तर्हि शब्दः ज्ञानरूपः शब्दः स शब्दः ज्ञानरूपः तादात्म्येन आत्मनि एव वर्तते तत्रैव शब्दोऽपि ज्ञानरूपः शब्दः वर्तते यतः ज्ञानरूपः शब्दः तादात्म्येन आत्मनि वर्तते तत्रैव उपस्थितिः अपि ज्ञानं वर्तते तदपि तादात्म्येन तत्र वर्तते अतः तत्र एतादृश महान् सम्बन्धः यदस्माभिः परिकल्प्यते स्वविषयक श्रावण प्रत्यक्ष समवायित्व इत्यादि विषयाः तत्र न कर्तव्याः भवन्ति इति वस्तुतः अत्र बहवः विचाराः वर्तन्ते परञ्च सम्याभावः वर्तते यतोहि अस्माकम् अन्ये आचार्याः अत्र उपस्थिताः सन्ति तेषामपि उद्बोधनं भविष्यति इदानीम् अस्माकं समक्षं राराज्यन्ते अस्य महाविद्यालयस्य परम दार्शनिकाः श्रद्धेयाः आचार्याः डॉक्टर सुमेश मिश्र महोदयाः तान् बारम्बारम् अहं प्रणमामि उपस्थितान् सर्वान् प्रणिपत्य इदानीं विरमामि ओम् धन्यवादाः आचार्याः भारतभूषण त्रिपाठी महोदयाः अस्मिन् सत्रे आचार्याः शब्दस्य विविध स्वरूपम् उपस्थापितवन्तः नित्यस्वरे शब्दस्य कार्यशब्दस्य प्रश्रसानुसारेण पुनः वाक्यपद्यानुसारेण शब्दस्य ज्ञानरूपशब्दम् अणुरूपशब्दम् वायुरूपशब्दम् आचार्याः अत्र उपस्थापितवन्तः आचार्याः अत्र जेन प्रकारेण स्व शब्दशास्त्रस्य या जीवंत परंपरा विद्यते इह जगति अस्याः परंपरायाः विवर्धनं जेन प्रकारेण आचार्यैः कृतम् अस्ति तत् प्रशंसायोग्यं वर्तते अतः महाविद्यालय पक्षतः आचार्याणां कृते धन्यवादं व्याहरामि पुनः यदा महाविद्यालयस्य एतादृश कार्यक्रमाः आगामिनि काले भविष्यन्ति तत्रापि आचार्याणाम् आशीर्वादं जेन प्रकारेण अस्माभिः कृते प्राप्यते तेनैव प्रकारेण निवेदयामि अपि महाविद्यालय पक्षतः धन्यवादाः आचार्याः त्रिपाठी महोदयाः नमामि।